ओं श्री गुरुमेधा दक्षिणामूर्तये नमः। विद्यारूपी महायोगी शुद्धज्ञानी पिनाकधृत् रत्नालंकृत सर्वांगो रत्नमाली जटाधरः गंगाधार्यचलावासी सर्वज्ञानी समाधिधृत् अप्रमेयो योगनिधिस्तारको भक्तवत्सलः ब्रह्मरूपी जगद्व्यापी विष्णुमूर्तिः पुरान्तकः उक्षवाहश्चर्मवासाः पीताम्बरविभूषणः मोक्षसिद्धिर्मोक्षदायी दानवारिर्जगत्पतिः विद्याधारी शुक्लतनुः विद्यादायी गणाधिपः पापापस्मृतिसंहर्ता शशिमौलिर्महास्वनः सामप्रियस्वयं साधुः सर्वदेवैर्नमस्कृतः हस्तवन्निधरः श्रीमान् मृगधारी च शङ्करः यज्ञनाथः क्रतुध्वंसी यज्ञभोक्ता यमान्तकः भक्तानुग्रहमूर्तिश्च भक्तसेव्यो वृषध्वजः भस्मोद्धूलितसर्वाङ्गोऽप्यक्षमालाधरो महान् तयि मूर्तिः परं ब्रह्म नागराजैरलङ्कृतः शान्तरूपो महाज्ञानी सर्वलोकविभूषणः अर्धनारीश्वरो देवो मुनिसेव्यः सुरोत्तमः व्याख्यानदेवो भगवान् अग्निचन्द्रात्कलोचनः जगत्स्रष्टा जगद्गोप्ता जगद्ध्वंसी त्रिलोचनः जगद्गुरुर्महादेवो महानन्दपरायणः जटाधारी महावीरो ज्ञानदेवैरलङ्कृतः व्योमगङ्गाजलस्नाता सिद्धसङ्घसमर्चितः तत्त्वमूर्तिर्महायोगी महासारस्वतप्रदः व्योममूर्तिश्च भक्तानामिष्टकामफलप्रदः वीरमूर्तिर्विरूपी च तेजोमूर्तिरणामयः वेदवेदाङ्गतत्त्वज्ञश्चतुष्षष्टिकलानिधिः भवरोगभयध्वंसी भक्तानामभयप्रदः नीलग्रीवो ललाटाक्षो गजचर्मा च ज्ञानदः अरोगी कामदहनस्तपस्वी विष्णुवल्लभः ब्रह्मचारी च सन्न्यासी गृहस्थाश्रमकारणः